श्रीसङ्कटनाशनगणेशस्तोत्रम् नारदोवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् ृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विज्ञराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु द्वादसहितानि नामानि त्रिसन्ध्यं यः नरः न च विज्ञभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थि लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र सञ्चयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कष्टनाशनं नाम गणेशस्तोत्रम् मुदा करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् न तासुभासुनाशकं न तं विनायकम् न ते तरातिभीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जरं न सुरेश्वरं निधिश्वरम् गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाश्यभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् रोगतामदोषतं सुसाहितिं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीमत् शङ्कराचार्यकृत श्री सम्पूर्णम् क्षुद्रघण्टानिनादाभिरामम् चलत्ताण्डवोद्धण्डवत्पद्मतालम् लसत्तुन्दिलाङ्गोपरिव्यालहारम् तमीडे। ध्वनित्वं स वीणालयोल्लासिवक्त्रम् स्फुरच्छुण्डदण्डोल्लसद्बीजपुरम् गलद्धर्पसौगन्ध्यलोलालिमालम् गणाधीशमीश्यानसूनुं तमी प्रकाशिजपारक्तरप्रसून प्रबालप्रभातारुणज्योतिरेकम् प्रलम्बोदरं वक्रतुंडैकदन्तम् गणाधीशमीशूनुं तमीडे विचित्रास्फुरद्रत्नमाला किरीटम् किरीटो लसच्चन्द्ररेखा विभूषम् विभूषैकभूषं भवध्वं सहेतुं गणाधीशमीशोनुं तमी बुदं चद्भुजावल्लरीदृश्यमूलो उच्चलद्भ्रूलताविभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरहिष्येव्यमानम् गणाधीश्यमी स्यानसोनुं तमे पुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवर्त्यै तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यम् परं पारमोङ्कारमाम्नाय गर्भं वदन्ती प्रगल्भं पुराणं तबीडे चिदानन्दसान्द्राय शान्ताय तुभ्यम् नमो विश्वकर्ते च हर्ते च तुभ्यम् नन्तलीलाय कैवल्यभासे नमो विश्वबीज प्रसीदेशे सूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने इति श्रीमत्शङ्कराचार्यकृत श्रीगणेशभुजङ्गम् श्रीगणेशभुजङ्गम्